शिवाष्टकं प्रभुं प्राणनादम् विभुं विश्वनादम् जगन्नाथनादं सदानन्दभाजम् भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुमीशानमीडे गळेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरं गैर्विशेष्यं शिवं शङ्करं शम्भुमीशानमीडे मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषादरन्तम् अनादिव्यपारं महामोहमारं शिवं शङ्करं शम्भुमिशानमीडे वटाधोनिवासं महाट्टहासं महापापनाशं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमिशानमीडे गिरीन्द्रात्मजा सङ्गृहीतार्थ देहं गिरौ संस्थितं सर्वदा पन्नगेहम् परब्रह्म ब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदां भोजनं राय कामं ददानम् ബലി വർധമാനം സുരാണം പ്രധാനം ശിവം ശങ്കരം ശംഭുമീശാനമീടേ ശരച്ചഗാത്രം ഗണാനന്ദം ത്രിനേത്രം പവിത്രം ധനേശ്യമിത്രം അപർണക്കളത്രം സദാസരിത്രം ശിവം ശരം ശംഭുമേശാനമീഡേ हरं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीडे स्वयं यः प्रभाते नरशूलपाणे पठेत्स्तोत्र स्तोत्ररत्नं त्रिह प्राप्य रत्नम् सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रै समाराध्य मोक्षं प्रयाति इति शिवाष्टकं सम्पूर्णं धन्यवादः